नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शिङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तु देवी नमस्ते गरुढारूढे दोदा सुरभयङ्करी सर्वपा

योगज्ञे योगसम्भूते नमोस्तुते. ते स्थूलसूक्ष्मे महारौद्रे महाशक्ते महोदरे महापापहरिदेवी महालक्ष्मीर्नमोस्तु ते परब्रह्मस्वरूपिणी परमेशि जगन्माता महालक्ष्मी ते श्वेताम्बरतरे देवि नानालङ्कारभूषिते जगत्सिते जगन्माता महालक्ष्मी ते लक्ष्मास्तकस्तोत्रं यः पटेद् भक्तिमान्न सर्वसिद्धिमवाप्नोति राजं प्राप्नोति सर्वदा एककाले पटेन् नित्यं महापापविनाशनम् द्विकालं यः पटेन् नित्यं धनधान्यसमन्वितः पठे नित्यं महाशत्रुविनाशनम् महालक्ष्मीद्भवेन् नित्यम् प्रसन्ना